वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। नमो नमः। नमः सर्वेभ्यः। मित्राणि भवतां सर्वेषां हार्दं स्वागतम्। अधुना वयं OPSC PGT संस्कृत इति परीक्षायाः मॉडेल पेपर अर्थात् आदर्शप्रश्नपत्रम् आलोचयामः। वयं जानीमः नवविंशतितमे दिनाङ्के सितम्बर मासस्य नवविंशतितमे दिनाङ्के संस्कृतप्रश्नपत्रस्य परीक्षा भविष्यति। अर्थात् आदौ प्रथमपत्रं तदनन्तरं नवविंशतितमे दिनाङ्के OPSC PGT संस्कृतपरीक्षा अस्ति। एकः एव मासः अवशिष्टः। बहवः छात्राः इष्टवन्तः यत् तेषां कृते मार्गदर्शनम् आवश्यकं, तदर्थमेव एतत् प्रश्नपत्रं मया समुपस्थापितं। तर्हि अत्र पाठ्यक्रमस्य ये अंशाः वर्तन्ते तानेव अंशान् आदाय केचन परीक्षायै उपयोगिनः प्रश्नाः वर्तन्ते। एतेषां प्रश्नानाम् आधारेण एव भवतां सिद्धता यदि भवति तर्हि भवन्तः निश्चयेन सफलाः भविष्यन्ति इति अहं विश्वसिमि। तर्हि चलतु आरभामहे। अत्र प्रथमः प्रश्नः अस्ति, ऋग्वेदस्य ऋत्विक् कः? तर्हि प्रत्येकमपि वेदस्य ऋत्विक् कः इति अस्माभिः ज्ञातव्यम्। अत्र केवलम् आदर्शप्रश्नः एषः। एतादृशाः अनेके प्रश्नाः भवितुम् अर्हन्ति। ऋग्वेदस्य ऋत्विक् कः, यजुर्वेदस्य ऋत्विक् कः, एवं ऋग्वेदाध्यायी शिष्यः कः। तर्हि अत्र ऋग्वेदस्य ऋत्विक् वर्तते होता। एतस्य सम्यक् उत्तरं भवति होता। तदनु प्रश्नः अस्ति, पुराणलक्षणेषु प्रतिसर्गः इत्यस्य को अर्थः? वयं जानीमः सर्गश्च प्रतिसर्गश्च वंशमन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम् इति वर्तते। तत्र पुराणलक्षणेषु प्रतिसर्गः इत्यनेन कस्य बोधः भवति? तर्हि प्रतिसर्गः इति कथनेन सृष्टेः लयः, विलयः अथवा प्रलयः इति वक्तुं शक्यते। सृष्टेः विनाशः प्रतिसर्ग इति कथनेन सृष्टेः लयः इति गम्यते। सत्यश्चित्रस्रवस्तमः इति एतद् विशेषणम् अस्ति। तत्र वेदेषु विद्यमानानां सूक्तानां ऋषिः कः, छन्दः किं, देवता का इति ज्ञातव्यं। पुनः देवतानामपि विशेषणानि ज्ञातव्यानि। तर्हि सत्यश्चित्रस्रवस्तमः इति कस्याः देवतायाः विशेषणम् इति अग्निदेवतायाः विशेषणम् अस्ति। तर्हि अग्नेः विशेषणम् इदम्। रामायणभूषणटीकायाः कर्ता कः? रामायणस्य यदा प्रश्नाः भवन्ति साधारणतः 24 इति कथनेन कस्य बोधः भवति? पुनः काण्डसङ्ख्या, बृहत्तमं काण्डं किं, लघुतमं काण्डं किं, पुनः कस्मिन् काण्डे कः विषयः वर्णितः, मङ्गलाचरणम् इति एते अंशाः अवलोकनीयाः। पुनः तत्र टीकाकाराः के भवन्ति इति अस्माभिः ज्ञातव्यम् अवश्यं। तर्हि रामायणभूषणटीकायाः कर्ता कः इति चेत् एतस्य सम्यक् उत्तरं भवति गोविन्दराजः। गोविन्दराजस्य टीका वर्तते रामायणभूषण इति। भारतीये आर्यभाषावर्गे न परिगण्यते। लिङ्ग्विस्टिक् यः अंशः अस्ति भाषाविज्ञानम् इति, तर्हि तत्र भारतीये आर्यभाषावर्गे कस्याः भाषायाः परिगणना न भवति? अवेस्ता, पालिः, प्राकृतम्, अपभ्रंशः। एतस्य सम्यक् उत्तरं भवति अवेस्ता। तर्हि अवेस्ता इति भाषायाः गणना तत्र न भवति आर्यभाषावर्गे। तत्र भाषावर्गः अस्ति भारोपीयभाषावर्गः इति। तत्र काः काः भाषाः आगच्छन्ति? वयम् अग्रे अग्रे नूतनेषु प्रश्नपत्रेषु सर्वान् अपि अंशान् अवलोकयामः, चर्चयामः। भवन्तः प्रतिदिनम् एकमेकं नूतनं प्रश्नपत्रं प्राप्स्यन्ति, येन भवतां सिद्धता अपि दृढीभूता भविष्यति। द्वियमुनम् इत्यत्र कः समासः? समासस्य यदा पठनं कुर्वन्ति तदानीं लघुसिद्धान्तकौमुदी इति ग्रन्थस्य आधारेण पठन्तु, तत् पर्याप्तं भवति। तर्हि द्वियमुनम् इति संख्यापूर्वो द्विगुः इति वयं जानीमः, परन्तु द्वि इति पदं संख्यापदं यमुना इति पदेन सह एव समस्यते। तर्हि अत्र नदीवाचकं पदम् अस्ति, अतः नदीभिश्च इति सूत्रेण तत्र अव्ययीभावः भवति। तर्हि द्वियमुनं, पञ्चगङ्गं, सप्तगोदावरम् इति एतादृशाः यदा समासाः भवन्ति
एतादृशानि समस्तपदानि दृश्यन्ते तत्र अव्ययीभावः इति समासः भवति, न तु द्विगुः। तदनन्तरं प्रश्नः अस्ति, वेदपुरुषस्य पादः कः? तत्र वेदाङ्गानि इति अंशः अस्ति। तत्र षडङ्गानि सन्ति, षट्सु अङ्गेषु पादः इति अनेन वेदपुरुषस्य पादः कः इति चेत् तर्हि एतस्य उत्तरं भवति छन्दः। शिक्षा भवति घ्राणं, कल्पः हस्तौ, व्याकरणं मुखं, छन्दः भवति पादः। तर्हि छन्दः पादौ तु वेदस्य, तर्हि वेदपुरुषस्य पादः वर्तते छन्दः। तर्हि एतस्य सम्यक् उत्तरं भवति छन्दः। तदनन्तरं प्रश्नः अस्ति, कौटिल्येन कति विद्याः मन्यन्ते? कौटिल्य अर्थशास्त्रम् इति अंशः अस्ति, धर्मशास्त्रस्य अयं विषयः। तर्हि तत्र विद्याः चतस्रः एव इति तत्र विनयाधिकारिके एव आदौ एव उच्यते, आन्वीक्षिकी, त्रयीवार्ता, दण्डनीतिः। तर्हि तत्र केचन ये मानवाः भवन्ति अर्थात् मनुसम्प्रदायः ये भवन्ति तर्हि ते तु आन्वीक्षिकी इति विद्यां न मन्यन्ते, परन्तु कौटिल्यः यः भवति अर्थात् चाणक्यः, तस्य मतानुसारं तत्र विद्याः चतस्रः एव भवन्ति। तर्हि चतस्रः विद्याः इति कौटिल्यमतेन तत्र चतस्रः विद्याः सन्ति, अन्वीक्षिकी, त्रयी, वार्ता, दण्डनीति। तेषु बहवः प्रश्नाः भवितुमर्हन्ति। वयं पृथक् रूपेण एकम् अंशम् आदाय के प्रश्नाः भवितुमर्हन्ति, धर्मशास्त्रस्य के प्रश्नाः, तेषां मोक् टेस्ट् भिन्नं, पुराणस्य भिन्नम्, एवं भिन्नभिन्नप्रकारेण वयम् आलोचयामः। गार्ग्य अजातशत्रुसंवादः कुत्र उपलभ्यते? संवादसूक्तानि भवन्ति, तत्र उपनिषद् इति एकः अंशः अस्ति। उपनिषद् वाक्यानि, महावाक्यानि अस्माभिः स्मरणीयानि। का उपनिषद् केन वेदेन सम्बद्धा तद् अस्माभिः ज्ञातव्यं। तत्र गार्ग्य अजातशत्रुसंवादः कुत्र अस्ति? बृहद् आरण्यक उपनिषदि इदं संवादसूक्तम् अस्ति। तर्हि अयं संवादः बृहदारण्यक उपनिषदि वर्तते। तदनु प्रश्नः अस्ति, हितोपदेशस्य मङ्गलाचरणे कः स्तूयते इति। तत्र कथासाहित्यं, फेबल्स्, फेरी टेल्स् इति अस्ति अंशः। कथासाहित्ये यथा पञ्चतन्त्रं, हितोपदेशः, बृहत्कथा, शुकसप्ततिः इति एते ग्रन्थाः सामान्यतया अस्माभिः पठनीयाः, तेषां परिचयः अस्माभिः ज्ञातव्यः। तर्हि हितोपदेशस्य मङ्गलाचरणं यद् वर्तते तत्र कस्य स्तुतिः क्रियते ग्रन्थकारेण? तत्र हितोपदेशस्य कर्ता कः भवति? नारायणः भवति। तर्हि तत्र नारायणः कं स्तौति? आदौ शिवम् एव स्तूयते, नाम स्तौति। तर्हि शिवस्य एव स्तुतिः तत्र क्रियते। तर्हि कः स्तूयते चेत् शिवः स्तूयते। वासवदत्तायां नायकः कः? वासवदत्ता इति वयं जानीमः कथाग्रन्थः अस्ति। वस्तुतः वासवदत्ता गद्यकाव्यं भवति। तर्हि तत्र सुबन्धुः यः भवति एतस्याः वासवदत्तायाः रचयिता वर्तते, श्लेषप्रधानं वर्तते। तत्र वासवदत्तायां नायकः कः? तर्हि तत्र नायकः भवति कन्दर्पकेतुः। महाभारतस्य सर्वबृहत् पर्व अस्ति, पर्व वर्तते। पश्यतु, एतादृशः प्रश्नः भवति। तत्र महाभारते अपि पर्वसङ्ख्या, पुनः कस्मिन् पर्वणि कः विषयः वर्णितः अस्ति, पुनः बृहत्तमं पर्व वर्तते, लघुतमं पर्व वर्तते। लघुतमम् अस्ति महाप्रस्थानिकपर्व, परन्तु सर्वबृहत् पर्व वर्तते शान्तिपर्व। तर्हि एतस्य सम्यक् उत्तरं भवति शान्तिपर्व। महाभारतं शतसाहस्रीसंहिता इति उच्यते। पुनः तस्य महाभारतस्य मङ्गलाचरणं किं, मङ्गलाचरणं कीदृशम्, एते अंशाः अस्माभिः अवलोकनीयाः। टीकाग्रन्थाः के, टीकाकाराः के, तान् भवान् किञ्चित् अवलोकयतु। अहं पुनः अग्रेपि एतादृशानि प्रश्नपत्राणि आनयामि, येन भवतां कृते सहयोगः भविष्यति। तलवकार आरण्यकं सामवेदस्य कया शाखया सम्बद्धम् अस्ति? तत्र तलवकार इति आरण्यकम् अस्ति। एतत् आरण्यकं सामवेदस्य वर्तते इति वयं जानीमः, परन्तु कया शाखया सम्बद्धं, कस्याः शाखायाः इदम् आरण्यकं? तर्हि एतस्य उत्तरं भवति जैमिनीयशाखा। जैमिनीयशाखासम्बद्धम् आरण्यकमस्ति तलवकारारण्यकम्। अतः कदाचित् कुत्रचित् तलवकार इति स्थाने तवल्कार इति अपि लिख्यते। ऋग्वेदस्य प्राचीनतमं भाष्यम् अस्ति। तर्हि ऋग्वेदस्य सर्वप्राचीनं भाष्यं भवति स्कन्दस्वामिनः। स्कन्दस्वामी तत्र सर्वप्राचीनभाष्यकारः वर्तते।
धात्रंसः इत्यत्र प्रवर्तते किं सूत्रं? तर्हि धात्रंसः इत्यत्र सन्धि इत्यस्य प्रश्नः अस्ति। धातृ धन अंश, तर्हि अत्र यणसन्धिः इति भवति। तर्हि यणसन्धिः यदा भवति धात्रंसः ऋकारस्थाने रकार आदेशः भवति, यतोहि अच् परे अस्ति। तर्हि इको यणचि इति सूत्रम् अत्र प्रवर्तते। उपान्वद्ध्याङ्वशः इत्यनेन विहितं कर्म, वयं जानीमः तत्र कर्म सप्तविधं भवति। इप्सितकर्म, अनिप्सितं कर्म इति तत्र विभाजनमपि सप्तधा क्रियते। अहं पूर्वमेव एतस्मिन् विषये उक्तवान्, यूट्यूब् मध्ये वीडियो अस्ति, भवन्तः पश्यन्तु। तत्र उपान्वद्ध्याङ्वशः अधिसिंस्थासां कर्म अभिनिविशश्च एतादृशैः सूत्रैः यत् कर्म विधीयते तत् कर्म कीदृशं कर्म भवति? तत् अन्यपूर्वककर्म भवति। तर्हि एतस्य उत्तरं भवति अन्यपूर्वकं कर्म। सांख्यमते न प्रकृतिर्न विकृतिः वर्तते। तर्हि मूलप्रकृतिः अविकृतिः, प्रकृतिविकृतयः सप्तः, षोडशकस्तु विकारो न प्रकृतिर्न विकृतिः पुरुषः इति वर्तते। अर्थात् एतस्य सम्यक् उत्तरं भवति पुरुषः इति। सहृदयानन्दमहाकाव्यस्य सर्गसङ्ख्या का? सहृदयानन्दमहाकाव्य इति एषः प्रश्नः कण्ट्रिब्यूशन् ऑफ ओडिशा टु संस्कृत लिटरेचर इत्यस्य अस्ति। तर्हि तत्रापि पृथक् रूपेण अस्माभिः के प्रश्नाः भवितुमर्हन्ति तेषामपि मोक् टेस्ट् अस्माभिः आलोचनीयः वर्तते। तर्हि सहृदयानन्दमहाकाव्यस्य कर्ता कः भवति? कृष्णानन्दः। तत्र सर्गसङ्ख्या का इति चेत् एतस्य सम्यक् उत्तरं भवति 15। तर्हि तत्र 15 सर्गाः तत्र सन्ति सर्गबन्धुमहाकाव्यम्, अतः महाकाव्यम् एतदपि वर्तते। अहो दुरन्ता बलवद्विरोधिता इति उक्तिः कुत्र वर्तते? तर्हि तत्र महाकाव्यानि सन्ति, महाकाव्येषु अपि प्रसिद्धाः सूक्तयः काः ताः अस्माभिः अवलोकनीयाः। महाकाव्यस्य सर्गसङ्ख्या, नायकः, नायिका, अङ्गिरसः, मङ्गलाचरणम्, एतत् सर्वम् अस्माभिः ज्ञातव्यं। रचयिता कः, रचयितुः तत्र परिचयः अस्माभिः सामान्येन ज्ञातव्यः। तर्हि अहो दुरन्ता बलवद्विरोधिता इति भारवेः एव किरातार्जुनीये इयम् उक्तिः वर्तते। तर्हि एतस्य उत्तरं भवति किरातार्जुनीये। नाटके अङ्गीरसः भवति। तर्हि नाटकं यद् भवति, नाटके अङ्गिरसः कः? नाटके तत्र शृङ्गारः वीरः इति उभौ अपि रसौ अङ्गिरसौ भवतः, परन्तु अत्र शृङ्गारः एकः एव विकल्पे प्रदत्तः अस्ति। तर्हि अत्र सम्यक् उत्तरं भवति शृङ्गारः। यदि शृङ्गारः नास्ति वीरः भवति तदपि समीचीनं भवति। तर्हि एवं प्रकारेण एतत् आदर्शप्रश्नपत्रं भवतां सर्वेषां परीक्षार्थिनां कृते उपयोगाय कल्पेत इति मे मतिः। भवतां सर्वेषां कृते मदीयाः शुभकामनाः वर्तन्ते। अग्रे अग्रे एकः मासः अवशिष्टः अस्ति। यथाशक्ति अहं प्रयतिष्ये भवतां कृते एतादृशानां प्रश्नानां सङ्कलनं कृत्वा प्रस्तोष्यामि, येन भवतां कृते अयं प्रयासः लाभाय कल्पेत। अस्तु, वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। यदि भवन्तः चिन्तयन्ति अयं प्रयासः अन्येषां कृते अपि उपकाराय कल्पते, तर्हि एतत् अन्येभ्यः अपि प्रेषयन्तु, येन सर्वेपि लाभान्विताः भविष्यन्ति।